बंधूंनो भगिनींनो आणि मित्रांनो मी रवींद्र चौधरी आपणा सर्वांना अभिवादन करीत आहे आज आपण दुर्गा सप्तशतीमधील नवव्या अध्यास प्रारंभ करीत आहोत हरी ओम अथ श्री दुर्गा सप्तशती ओम नम शंडिकाय अथ नवमोध्याय वध अथ ध्यानम ॐ बन्धोकाञ्चननिभं रुचिराक्षमालाम् पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुषकलावरणं त्रिनेत्रम् अर्धाम्बिके शमनिशं वपुराक्रयामि ॐ राजोवाच विचित्रमिदमाख्यातम् भगवन् भवता मम देव्याश्रितम् आहात्म्यं रक्तबीजवधाश्रितम् भूयेश्येष्याम्यहं श्रोतुम् रक्तबीजे निपातिते चकारशुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिर्वाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानम् महासैन्यम् विलोक्या मुर्षमुद्वहम् अभ्यधावन्निशुम्भोत् मुख्यया सूरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्ट उष्टपुटाः क्रुद्धा हन्तुम् आयगान् महावीर्यः शुम्भोऽपि स्वबले वृतः निहन्तुम् चण्डिकाम् कोपात् कृत्वा युद्धम् तु मातृभीः ततो युद्धमति वासिद्धेव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रम् मेघयोरिव वर्षतोः वर्ष चिच्छेदास्तां शरास्ताभ्याम् चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्रौ भैरसुरेश्वरौ निशुम्भो निशेतम् खड्गम् चर्म चादाय सुप्रभम् अताडय मूर्निम् सिंहम् देव्यावाहनमुत्तमम् ताडिते वाहने देवि क्षुरप्रेणासिमुत्तमम् निशुम्भशाशुचिच्छेद चर्म चाप्येष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिम् चिक्षेप सोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् कोपाद् मातो शूलम् जगराह दानवः आयान्तम् पुष्टिपातेन देवी चूर्णयत् तच्चाप्यचूर्णयत् गदाम् सोऽपि चिक्षेप चण्डिकान् प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तम् तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणोभैरपातयद्भूतले तस्मिन्निपतिते भूमौ निशुम्भो भीमविक्रमे भ्रातर्यतीव संक्रुद्ध अम्बिकाम् स रथसता अत्युच्चैर्गृहृतपरमायुधैः भुजैरष्टा अविरस्तुलैर्व्याप्या शेषम्बभौ न वा तमायान्तं समालोक्य देवी शङ्खमवादयत् या शब्दं चापि धनुःशकारातीव दुःसहं पूरयामास ककुः निजघण्टास्वनेन च समस्तैत्यसैन्यानां तेजो वदविदायिना ततसिंहो महानादै, स्याजितेव महामदैः पूरयामास गङ्गाम् तथैव दिशो दश ततःकाली समुत्पत्य गगनां शाम् ताडयत् कराभ्यां तन्निनादेन प्राङ्क्वनास्तेति रोहिताः हा। अट्टाट्टहासं शिवम् शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ दुरात्मस्तिष्ठतिष्ठेति व्याजहारम्बिका यदा तदा चेत्त विहितं देवैराकाशसंस्थितैः शुम्भेनागत्यया शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ती वह्निकूटाभः सा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरम् निर्घातनिस्वनो घोरो जितवान् वनिपते शुम्भमुक्ताञ्शरा शुंब देवी शुम्भस्तस्प्रताञ्शराक्रैः शतशोतसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानतमा स तदाभिहतो भूमो मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजगान् शरैर्देवीम् कालीम् केसरिणम् तथा पुनश्चकृत्वा बाहुनामयुतम् धनुजेश्वरः नदिति, जश्छादयामास चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गातिनाशिनि चिच्छेदतानि चक्राणि स्वशरैः सायङ्काष्ठतान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत् वै हन्तुम् दैत्यसेना समावृतः तस्यापतत एवाशु गदाञ्चिच्छेद चण्डिका खड्गेण शितधारेण स च शूलम् समाददे शूलहस्तम् समायान्तं निशुम्भम् मम रार्दनम् वेगाविद्येन चण्डिका भिन्नस्य तस्य स्यूलेन हृदयान्निःसृतोपरः परहा, महावीर्यस्तिष्ठेति महा पुरुषो वदन् तस्य निष्कामतो देवि रहस्य स्ववनवत्ततः शिरश्चिच्छेदखड्गेन ततोऽसावपदधुवि ततसिंहस्यखादोऽग्रम् दंष्ट्राक्षुण्णशिरोधरान् असुरांस्तांस्तथा काली शिवदूती तथापरान् कौमारिशक्तिनिर्भिन्ना केचिन्नेषुर्महासुराः ब्रह्माणि मन्त्रपूतेन तोयेन्नान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना था परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डं खण्डं चक्रेण वैष्णव्या दानवाकृताः वज्रेण च विमुक्तेन तथा परि केचिद्विने शुरः नष्टा केचिन्नष्टा महाहवा पक्षिताश्चापरे काली शिवदूतीमृगाधिपैः ओम् पुराणे पुराणेके मन्वंतरे, देवी महात्मे शुंभ निशुंभ सेनानी धूम्रलोचन वधो नाम नव्या झालेली श्री दुर्गा सप्तशती पठणाची सेवा श्रीदेवी मातेचे चरणी समर्पण करीत आहे हे देवी पठण करताना काही चुकीचे उच्चार झाले असल्यास मला क्षमा कर क्षमस्वअपराधम क्षमस्व क्षमस्वअपराधम मी रवींद्र चौधरी आपण सर्वांना नम्र विनंती करतो की आपण माझे चॅनलला लाईक करा शेअर करा कमेंट करा आणि सबस्क्राईब करून लाल घंटीचे बटन दावा धन्यवाद धन्यवाद धन्यवाद, धन्यवाद।